ओम श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरादित्यमन्तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य भ्वादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चतुस्सप्ततितमः पाठः गतपाठः प्रवृत्तः। अस्मिन् चतुस्सप्ततितमे पाठे अस्माभिः सर्वादौ 80-उत्तरशततमः धातुः भेज्र इति धातुः गतिकुत्सनयोः अर्थयोः यः भवति तस्य रूपाणि दृष्टानि। भेज्रभ्राज्रदीप्तौ ततः ईजगतिकुत्सनयोः इत्यपि धातुः तत्र पठितः। ततः शुचशोके कुचशब्दे तारे नाम ईजिति धातोः अनन्तरं परस्मैपदिनः इतः अग्रे 72 धातवः पठिष्यन्ते इति उक्तम्। तत्र तेषु केचन धातवः शुचशोके कुचशब्दे तारे कुञ्च कृञ्च कौटिल्याल्पीभावयोः लुञ्च अपनयने अञ्चु गतिपूजनयोः वञ्चु चञ्चु तञ्चु त्वञ्चु मृञ्चु एते च गत्यर्थकेषु धातवः पठिताः। गतपाठस्य अन्ते 93-उत्तरशततमः धातुः मृञ्चु इति तत्र अस्माभिः पठितः। ततः तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। पूजायां द्वितीनाञ्चेः पूजायाम् इति निषेधात् इति भावः। वञ्चु चञ्चु तञ्चु इति आद्याः षड् नोपधाः अनुस्वारपरसवर्णाभ्यां ञकारनिर्देशः तथा च तेषामाशीर्लिङि अनिदितामिति नलोपः तदाह वच्यादिति लुङि अम्रुञ्चीत् अम्लुञ्चीदिति नोपधयो रूपं सिज्लोपः इति इमाः व्याख्यायाः पङ्क्तयश्च गते पाठे पठिताः। अधुना तावत् अग्रे यद्यपि सूत्रं प्रति व्याख्याता इङ्गितं कुर्वन्नस्ति, परन्तु ततः पूर्वं तत्र म्लुञ्चु इति यः धातुः वर्तते तस्य रूपाणि अपि अस्माभिः वक्तव्यानि वर्तन्ते। एतावान् विषयः गते पाठे अस्माभिः विचारितः, रूपाणि च उक्तानि। अयं चतुस्सप्ततितमः पाठः प्रकरणस्यास्य प्रवृत्तः। अधुना तावत् भ्वादिप्रकरणस्यास्य अस्माकं क्रमे 75तमः पाठः आरब्धो भवति। तत्र तद् गत्यर्थकेषु परिगणितेषु म्लुञ्चु इति धातुः अग्रिमः यः वर्तते तस्य रूपाणि वयं वदामः। परस्मैपदिषु वयं भवामः इत्यपि बुद्धौ स्थापयित्वा रूपाणि वक्तव्यानि। म्लुञ्चु इति उदित् वर्तते, म्लुञ्च इति अवशिष्यते। अतः म्लुञ्चति म्लुञ्चतः म्लुञ्चन्ति म्लुञ्चसि म्लुञ्चथः म्लुञ्चथः म्लुञ्चामि म्लुञ्चावः म्लुञ्चामः। लिटि मुम्लुञ्च मुम्लुञ्चतुः मुम्लुञ्चुः मुम्लुञ्चिथः मुम्लुञ्चथुः मुम्लुञ्च मुम्लुञ्च मुम्लुञ्चिव मुम्लुञ्चिव मुम्लुन् मुम्लुञ्चिम बहुवचने। ततः तत्र लुट् वर्तते। म्लुञ्चिता म्लुञ्चितारो म्लुञ्चितारः म्लुञ्चितासि म्लुञ्चितास्थः म्लुञ्चितास्थं म्लुञ्चितास्मि म्लुञ्चितास्वः म्लुञ्चितास्मः। ततः लृट् म्लुञ्चिष्यति म्लुञ्चिष्यतः म्लुञ्चिष्यन्ति म्लुञ्चिष्यसि म्लुञ्चिष्यथः म्लुञ्चिष्यथः म्लुञ्चिष्यामि म्लुञ्चिष्यावः म्लुञ्चिष्यामः। लोट् म्लुञ्चतु म्लुञ्चतात् म्लुञ्चतां म्लुञ्च्यन्तु म्लुञ्च म्लुञ्चतात् म्लुञ्चतं म्लुञ्चत
म्लुञ्चानि म्लुञ्चाव म्लुञ्चाम अम्लुञ्चत् अम्लुञ्चताम् अम्लुञ्चन् लङः आरम्भः भवति अम्लुञ्चत् अम्लुञ्चताम् अम्लुञ्चन् अम्लुञ्चः अम्लुञ्चतम् अम्लुञ्चत अम्लुञ्चम् अम्लुञ्चाव अम्लुञ्चाम लिङ् म्लुञ्चेत् म्लुञ्चेतां म्लुञ्चेयुः म्लुञ्चेः म्लुञ्चेतं म्लुञ्चेत म्लुञ्चेयं म्लुञ्चेव म्लुञ्चेम ततः अग्रे आशीर्लिङ् म्लुच्यात् यतोहि नोपदः अयं धातुः अतः अनिदितां हलुपधायाः ङितित्यनेन अस्य ञकाररूपेण श्रूयमाणस्य नकारस्य अर्थात् तस्य अनुस्वारः भवति अनुस्वारत्वात् परसवर्णत्वं लभ्यते अतः कृत्वा तत्र तस्य नकारस्य अनिदितां हलुपधायाः ङिति इत्यनेन लोपः भवति अतः म्लुच्यात् म्लुच्यास्तां म्लुच्यासुः म्लुच्याः म्लुच्यास्तं म्लुच्यास्तं म्लुच्यासं म्लुच्यास्व म्लुच्यास्म एवं रूपाणि अत्र ज्ञेयानि ततः अम्लुञ्चीत् अम्लुञ्चिष्टां नाम लुङ् अम्लुञ्चीत् अम्लुञ्चिष्टाम् अम्लुञ्चिषुः अम्लुञ्चीः अम्लुञ्चिष्टम् अम्लुञ्चिष्ट अम्लुञ्चिषम् अम्लुञ्चिष्व अम्लुञ्चिष्म तदनन्तरं लृङ्लकारः अम्लुञ्चिष्यत् अम्लुञ्चिष्यताम् अम्लुञ्चिष्यन् अम्लुञ्चिष्यः अम्लुञ्चिष्यताम् अम्लुञ्चिष्यतम् अम्लुञ्चिष्यत अम्लुञ्चिष्यम् अम्लुञ्चिष्याव अम्लुञ्चिष्याम इति म्लुञ्चधातोः रूपाणि अत्र दृष्टानि समीचीनम् इदानीम् अग्रे वर्तते धातुः नाम गत्यर्थकेषु एषु मृचु 95-शततमः धातुः तदनन्तरं म्लुचु 96-शततमः धातुः सम्यक् अस्य धातोः रूपाणि नाम आदौ यथा अत्र मृचु इति धातुः पठितः किल तस्य मृचु धातोः रूपाणि आदौ वयं वदामः तत्र यः विशेषः अस्ति सः विशेषः लुङि वर्तते अतः लुङः पूर्वं यावन्ति रूपाणि अत्र भवन्ति तावन्ति रूपाणि आदौ अत्र कथयामः मृचु उदित् अस्ति मृच् इति अवशिष्यते उदुपधः वर्तते अतः पुंन्द्रौपधस्य चैतन्येन गुणः भवति म्रोच् इति धातुः सिद्धः भवति नाम म्रोचति इति रूपं भवति लटिति पिशपि गुणे च म्रोचति इति क्रियापदम् अत्र लटि भवति एवञ्च अन्यानि रूपाणि म्रोचति म्रोचतः म्रोचन्ति म्रोचसि म्रोचथः म्रोचथः म्रोचामि म्रोचावः म्रोचामः तदनन्तरं लिटि तदेव मृच् मृच् अ मुमृच् अ लघुपदगुणः मुम्रोच अ एवं खलु अतः प्रकृते मुम्रोच इति रूपं भवति द्विवचने बहुवचने तु लघुपदगुणः न भवति यतोहि असंयोगात् लिट् कित् इत्यनेन लिटः कित्वं भवति अतः तर्हि प्रकृते मुम्रोच मुम्रुचतुः मुम्रुचुः एवं खलु मुम्रोचितः मुम्रुचथुः मुम्रोच मुम्रुच मुम्रोच मुम्रुचिव मुम्रुचिम लुटि म्रोचिता म्रोचितारो म्रोचितारः म्रोचितासि म्रोचितास्थः म्रोचितास्थ म्रोचितास्मि म्रोचितास्वः म्रोचितास्मः तदनन्तरं लृट् म्रोचिष्यति म्रोचिष्यतः म्रोचिष्यन्ति म्रोचिष्यसि म्रोचिष्यथः म्रोचिष्यथः म्रोचिष्यामि म्रोचिष्यावः म्रोचिष्यामः तदनन्तरं लुट् म्रोचतु म्रोचतात् म्रोचतां म्रोचन्तु म्रोचतात् म्रोचतं म्रोचत म्रोचानि म्रोचावः म्रोचानि म्रोचाव म्रोचाम लङि अम्रोचत् अम्रोचताम् अम्रोचन् अम्रोचः अम्रोचतम् अम्रोचत अम्रोचम् अम्रोचाव अम्रोचाम तदनन्तरं विधिलिङ् म्रोचेत् म्रोचेतां म्रोचेयुः म्रोचेः म्रोचेतं म्रोचेत म्रोचेयं म्रोचेव म्रोचेम आशीर्लिङ्गि मृच्यात् मृच्यास्तां मृच्यासुः मृच्याः मृच्यास्तं मृच्यास्तं मृच्यासं मृच्यासं मृच्यास्व मृच्यास्म सम्यक् लुङि अत्र विशेषः वर्तते तदर्थमग्रिमं सूत्रं पठनीयं वर्तते ततः पूर्वं वयं
अग्रिमः धातुः अस्ति खलु म्लुचु इति धातुः, तस्यापि आशीर्लिङ्गं यावत् रूपाणि वदामः, एवं खलु। अस्तु, ततः परमेव तस्यापि लङः लृङः च रूपाणि, लुङः लृङः च रूपाणि वदिष्यामः। मृच् इत्यस्यापि लुङः लृङः च रूपाणि वदिष्यामः। अस्तु, म्लुच् इत्यस्य तदेव पुगन्तलघुपदगुणः भविष्यति। अतः म्लोचति म्लोचतः म्लोचन्ति म्लोचसि म्लोचतः म्लोचतः म्लोचामि म्लोचावः म्लोचामः। तदनन्तरं लिटि मुम्लोच मुम्लोच मुम्लुच्चतुः मुम्लुचुः मुम्लोचितः मुम्लुचथुः मुम्लुच मुम्लोच मुम्लुचिव मुम्लुचिम। सम्यक्। तदनन्तरं लुटि तत्र म्लोचिता म्लोचितारो म्लोचितारः म्लोचितासि म्लोचितास्थः म्लोचितास्थः म्लोचितास्मि म्लोचितास्वः म्लोचितास्मः। लृटि म्लोचिष्यति म्लोचिष्यतः म्लोचिष्यन्ति म्लोचिष्यसि म्लोचिष्यथः म्लोचिष्यथः म्लोचिष्यामि म्लोचिष्यावः म्लोचिष्यामः। ततः लुटि म्लोचतु म्लोचता म्लोचतु म्लोचतात् म्लोचतां म्लोचन्तु म्लोच नैव म्लो कथं मध्यमपुरुषस्य एकवचने म्लोच एवं म्लोच म्लोचतां म्लोच म्लोचतं म्लोच म्लोचतात् म्लोचतं म्लोचत इति मध्यमपुरुषः। उत्तमपुरुषे म्लोचानि म्लोचाव म्लोचामः। लङ् अम्लोचत् अम्लोचताम् अम्लोचन् अम्लोचः अम्लोचतम् अम्लोचत अम्लोचम् अम्लोचाव अम्लोचामः। ततः अग्रे लिङ् लकारः भवति। म्लोचेत् म्लोचेतां म्लोचेयुः म्लोचेयः म्लोचेतं म्लोचेतं म्लोचेयं म्लोचेव म्लोचेमः। ततः आशीर्लिङ् म्लुच्चात् म्लुच्चास्तां म्लुच्चासुः म्लुच्चाः म्लुच्चास्तु म्लुच्चास्तु म्लुच्चासं म्लुच्चास्व म्लुच्चास्म। सम्यक्। इतः अग्रे यः लकारः अस्ति लुङ्, तत्रापि विशेषः वर्तते। अतः मृच् म्लुच् इत्यनयोः द्वयोः लुङः लृङः च रूपाणि अनन्तरं वदिष्यामः। लुङि तत्र कश्चन विशेषः वर्तते, तदर्थम् अग्रे सूत्रं पठनीयं वर्तते। सम्यक्। तदर्थम् अग्रे व्याख्याता इङ्गितं करोति जृस्तम्भु। मूले च सूत्रं यत् प्रदत्तं वर्तते तद् वयं पठामः। तृतीयाध्यायस्य प्रथमपादस्य 58तमम् इदं सूत्रं भवति। सम्यक्। अतः तत्र पठामः। जृस्तम्भुं मृचुं लुचु ग्रुचु ग्लुचु ग्लुञ्चु ष्विभ्यश्च। पुनः वदामि। जृस्तम्भुं मृचुं लुचु ग्रुचु ग्लुचु ग्लुञ्चु ष्विभ्यश्च। सम्यक्। प्रकृते सूत्रस्य तत्र अस्माभिः विग्रहः ज्ञेयः। सम्यक्। तत्र जृश्च स्तम्भुश्च मृचुश्च म्लुचुश्च। पश्यन्तु, मृचु म्लुचु इति धातुद्वयं यद् गत्यर्थकेषु अस्माभिः पठ्यमानं वर्तते तदत्र उपस्थितं खलु। ग्रुचुश्च ग्लुचुश्च ग्लुञ्चुश्च श्विश्च। जृस्तम्भु मृचु म्लुचु ग्रुचु ग्लुचु ग्लुञ्चु श्वयः, एवं खलु। इतरेतरयोगद्वन्द्वः भवति। तेभ्यः जृस्तम्भुं मृचुं लुचु ग्रुचु ग्लुचु ग्लुचु ग्लुञ्चु ष्विभ्यः। सम्यक्। पञ्चमी विभक्तेः बहुवचनान्तम् इदं पदं भवति। व्याख्याता कथयति च्लेः सिच् इत्यतः च्लेः इति अस्यति वक्तिख्यातिभ्योम् इत्यतः अङ् इति इरितो वा इत्यतः वा इति च अनुवर्तते। नाम इदं सर्वमत्र अनुवृत्त्या लभ्यते। सम्यक्। तदाह अतः कथयति किम् एभ्यश्च्लेश्चं वेति। तत्र सूत्रार्थः मूले द्रष्टव्यः। एभ्यः, एभ्यः नाम केभ्यः? ये जृस्तम्भु मृचु म्लुचु ग्रुचु ग्लुचु ग्लुञ्चु श्वि एते अष्टधातवः सूत्रे पठिताः खलु। एतेभ्यः अष्टभ्यः धातुभ्यः इत्यर्थः। च्लेः नाम यः विहितः च्लि इति विकरणप्रत्ययः,
एवं खलु च्लेः सिच् च्लि लुङि इति खलु अस्माभिः पठितं पूर्वं। कथयति च्लेः अङ् वा नाम च्लेः स्थाने अङ् विकल्पेन भवति। सर्वान् धातून् परिचाययन्नस्ति। जृषवयो हानुं स्तम्भु सौत्रो धातुः। अत्र जृ इत्यनेन जृष् इति धातुः ग्राह्यः इति कथयन्नस्ति। स्तम्भु इति धातुः सः तु सौत्रः धातुः, नाम तस्य अत्रैव निर्देशः कृतः वर्तते। सौत्रत्वात् धातुत्वं ग्राह्यं धातुपाठे नास्ति सः धातुः इत्यर्थः। कथयति मृचुं लुचू गत्यर्थौ तौ तु अत्रैव अस्माभिः पठितौ। तत्र 95-तमः मृचु इति धातुः, 96-तमः मृचु इति च धातुः। सम्यक् कथयति ग्रुचु ग्लुचु स्तेयकरणे। एतद् धातुद्वयं यद् दत्तं वर्तते तत् स्तेयकरणे नाम चौर्यकरणे वर्तते। ग्लुञ्चु गतौ, ग्लुञ्चु इति धातुः गत्यर्थकः वर्तते। सम्यक् अग्रे क्वचित् पठ्येत, तत्र अवधानं कर्तव्यम्। अग्रे कथयति इत्येतेभ्यः इत्यर्थः। अस्तु, व्याख्यात्रापि धातवः परिचायिताः अर्थविवरणपूर्वकं। तर्हि च्लेः अङ् भवति। सम्यक्, अतः तत्र व्याख्याता कथयति अग्रे अमृचत् इति। मूले पश्यन्तु अमृच्युत् इति अस्ति, तत्र दोषः अस्ति लेखने। तं दोषं परिष्कुर्वन्तु। चकारात् परतः यः उकारः तत्र अस्ति दृश्यमानः तम् अपसारयन्तु, अमृचत् इत्येव कुर्वन्तु। तर्हि किम् अस्ति नाम च्लि यः वर्तते तस्य स्थाने अत्र सिच् न भवति, अतः सिचः अत्र अङ् भवति। अतः अ इति अवशिष्यते। सम्यक्, अतः प्रकृते सिच् नास्ति इति कारणात् इडागमः अपि न भवति, ईडागमः अपि न भवति। सः अङ् तथैव तिष्ठति, अतः अमृचत् इत्येवम् अत्र रूपं तिष्ठति। सम्यक्, अतः प्रकृते तदेव व्याख्याता कथयति च्लेः अङि सति ङित्वान् लघुपदगुणः, नाम अङ् यः वर्तते तस्य अ अवशिष्यते, यः च्लेः स्थाने विहितः वर्तते। अतः पुगन्तलघुपदस्य चैतन्येन तत्र गृच् मृच् इत्यत्र यः उकारः वर्तते तस्य उकारस्य गुणो न भवति इति भावः। सम्यक्, ततः अग्रे कथयति अम्रोचीत् इति। आदौ तत्र अङ् पक्षे एव रूपाणि अत्र वयं वदेम। तर्हि अङः पक्षे कथं रूपाणि अमृचत्, अमृचत्, अमृचताम्, अमृचन्, अमृचः, अमृचतम्, अमृचत, अमृचम्, अमृचत्, अमृचाव, अमृचाम। सम्यक्, एवं रीत्या रूपाणि अत्र भविष्यन्ति। सम्यक्, लङि तु अम्रोचत् इति स्मर्तव्यम्। सम्यक्, लङि अत्र च ओकारस्य भेदः वर्तते, तावदेव। यतोहि अङ् अत्र वर्तते च्लेः स्थाने इति कृत्वा गुणः न भवति। सम्यक्, तदभावे उक्तमेव अम्रोचीत् इति। सम्यक्, सिच् भवति, सिचः ईडागमः भवति, अपृक्तस्य ईडागमः भवति, पुनः इट् ईट् इत्यनेन सिचः लोपः भवति। यथा पूर्वम् अस्माभिः अन्येषां रूपाणां सिद्धिः उच्यते तद्वदेव भवति। अतः तदा किञ्च अत्र तु लघुपदगुणोऽपि भवति। अतः अम्रोचीत्, अम्रोचिष्टाम्, अम्रोचिष्टा नैव अम्रोचिषुः। ततः मध्यमपुरुषे अम्रोचीः, अम्रोचिष्टम्, अम्रोचिष्टा, अम्रोचिषम्, अम्रोचिष्व, अम्रोचिष्मा एवं रूपाणि अत्र भवन्ति। सम्यक्, अस्य अधुना लृङ् लकारस्यापि वदामः एव, यद्यपि तत्र अस्य सूत्रस्य प्रयोजनं नास्ति, तथापि रूपं तु वदामः। अम्रोचिष्यत, अम्रोचिषेत्, अम्रोचिष्यत् आत्मनेपदी वर्तते, अतः अम्रोचिष्यत्, अम्रोचिष्यताम्, अम्रोचिष्यन्, अम्रोचिष्यः, अम्रोचिष्यतम्, अम्रोचिष्यत, अम्रोचिष्यम्, अम्रोचिष्याव, अम्रोचिष्याम। सम्यक्, अग्रे लुचु इति धातुः अस्ति खलु, तस्य अस्माभिः आशीर्लिङ् लकारं यावत् रूपाणि उक्तान्येव खलु। अतः वयम् अग्रे
तस्यापि अङः पक्षे आदौ रूपाणि वदामः, तदनन्तरम् अङभावपक्षे रूपाणि वदामः। तत्र मूले तानि रूपाणि प्रदत्तानि वर्तन्ते, दृश्यन्ते च। अम्लुचत् अम्लोचीत् इति। तर्हि अम्लुचत् इति इत्यादीनि आदौ वदामः। अम्लुचत् अम्लुचताम् अम्लुचताम् अम्लुचन् अम्लुचः अम्लुचतम् अम्लुचत अम्लुचम् अम्लुचाव अम्लुचाम। सम्यक्। तदनन्तरं लृङि अपि अस्य रूपाणि वदामः। अम्लोचिष्यत् अम्लोचिष्यताम् अम्लोचिष्यन् अम्लोचिष्यः अम्लोचिष्यतम् अम्लोचिष्यत अम्लोचिष्यम् अम्लोचिष्याव अम्लोचिष्याम। सम्यक्। तदनन्तरं तत्र अग्रे पश्यामः। तर्हि अयं विशेषः अस्माभिः अग्रे एषु अवशिष्टेषु षट्सु धातुषु बुद्धौ स्थापनीयः। अवशिष्टाः के? जृ स्तम्भु, गुरुचु ग्लुचु ग्लुञ्चु अपि च श्वी इति। सम्यक्। तत्र चिलेः स्थाने अङादेशः विकल्पेन अग्रे अस्माभिः सर्वत्र अवधेयः येषाम् अष्टानां धातूनां विषये। सम्यक्। अग्रे कथ्यते गुरुचु ग्लुचु। सम्यक्। अस्मिन् सूत्रे गुरुचु इत्यपि धातुः पठितः, ग्लुचु इत्यपि धातुः पठितः वर्तते। तत्र धातुपाठे तद्धातुद्वयम् अग्रे अस्ति अपि। सम्यक्। अतः गुरुचु ग्लुचु। व्याख्याता कथयति जृस्तम्भु इति अङ् वा इत्यत आह अग्रुचत् अग्रोचीदिति न लुङः विषये कथयन् अस्ति। मूले पश्यन्तु। तत्र गुरुचु ग्लुचु कुजु खुजु स्तेयकरणे जुग्रोच। जुग्रोच इति गुरुचधातोः विषये एव कथयन् अस्ति। तदनन्तरम् अग्रुचत् अग्रोचीत् इत्यपि गुरुचधातोः लुङि कथयन् अस्ति, जृस्तम्भु इति अङ् विकल्पं पुरस्कृत्य। तदनन्तरम् अग्लुचत् अग्लोचीत् इति ग्लुचु इति धातोः विषये कथयन् अस्ति। सम्यक्। तदनन्तरम् अकोजीत् अखोजीत् इति कुजु खुजु इति धातूनां विषये धातोः लुङ्लकारस्य एकमेकं रूपं कथयन् अस्ति। तत्र व्याख्याता कथयति अथ द्वितीयस्य अङ् विकल्पमुदाहरति अग्लुचत् अग्लोचीत् इति। अङि सति ङत्वात् नलभूपदगुणः अङभावे सिजलोपः इति। सम्यक्। अस्तु। इति सैद्धान्तिकं सर्वम् अस्माभिः विचारितम्। इदानीं वयं रूपाणि वदामः, सर्वान् नियमान् बुद्धौ स्थापयन्तः। तत्र गुरुचु इति अस्ति किल। तर्हि लघुपदगुणः भविष्यति लटि। अतः तत्र ग्रोचति ग्रोचतः ग्रोचन्ति। एते अपि धातवः तत्र स्तेयकरणे सन्ति। एते गत्यर्थकाः न सन्ति। गुरुचु ग्लुचु कुजु खुजु स्तेयकरणे नाम चौर्यार्थे चौर्यकरणे वर्तन्ते इति भावः। सम्यक्। तर्हि पश्यन्तु कति धातवः युगपत् लब्धाः चौर्यार्थकाः। अस्तु। तर्हि ग्रोचति ग्रोचतः ग्रोचन्ति ग्रोचसि ग्रोचथः ग्रोचथः ग्रोचामि ग्रोचावः ग्रोचामः। लिटि तत्र एकं रूपं दत्तं वर्तते मूले जुग्रोच। अतः जुग्रोच जुग्रुचतुः जुग्रुचुः जुग्रोचिथ जुग्रुचथुः जुग्रुचथुः जुग्रुचुः जुग्रुच बहुवचने, मध्यमपुरुष बहुवचने, उत्तमपुरुषे जुग्रोच जुग्रुचिव जुग्रुचिम। तदनन्तरं लुट् ग्रोचिता ग्रोचितारो ग्रोचितारः ग्रोचितासि ग्रोचितास्थः ग्रोचितास्थ ग्रोचितास्मि ग्रोचितास्वः ग्रोचितास्मः। लृट् ग्रोचिष्यति ग्रोचिष्यतः ग्रोचिष्यन्ति ग्रोचिष्यसि ग्रोचिष्यथः ग्रोचिष्यथः ग्रोचिष्यामि ग्रोचिष्यावः ग्रोचिष्यामः। ततः लुट् ग्रोचतु ग्रोचतात् ग्रोचतां नैव लोट् लोट् ग्रोचतु ग्रोचतात् ग्रोचतां ग्रोचन्तु ग्रोचतात ग्रोचतं ग्रोचता ग्रोचानि ग्रोचाव ग्रोचामां। ततः लङ् अग्रोचत् अग्रोचताम् अग्रोचन् अग्रोचः अग्रोचतम् अग्रोचत नैव मध्यमपुरुषं पुनः वदामि। अग्रोचः अग्रोचतम् अग्रोचत अग्रोचम् अग्रोचाव अग्रोचाम। लिङ् ग्रोचेत ग्रोचेतां ग्रोचेयुः ग्रोचेः ग्रोचेतं ग्रोचेत ग्रोचेयं ग्रोचेव ग्रोचेम। आशीर्लिङ् लकारः। गृच्यात् गृच्यास्तां गृच्यासुः गृच्याः गृच्यास्तं गृच्यास्थ गृच्यासं गृच्यास्व गृच्यास्म। लुङ् लकारे तदेव जृस्तम्भु मृचु
लुचु ग्लुचु ग्लुचु ग्लुञ्चु षिभ्यश्च इति सूत्रं समर्थव्यं विकल्पेन अङ् भवति। अतः अङः पक्षे अग्रुचत् अग्रुचताम् अग्रुचन् अग्रुचः अग्रुचतम् अग्रुचत अग्रुचम् अग्रुचाव अग्रुचाम। सम्यक्। तादभावपक्षे तत्र अग्रोचीत अग्रोचिष्टाम् अग्रोचिषु अग्रोचिः अग्रोचिष्टम् अग्रोचिष्ट अग्रोचिषम् अग्रोचिष्व अग्रोचिष्म। सम्यक्। लृङि अग्रोचिष्यत् अग्रोचिष्यताम् अग्रोचिष्यन् अग्रोचिष्यः अग्रोचिष्यत्तम् अग्रोचिष्यत अग्रोचिष्यम् अग्रोचिष्याव अग्रोचिष्याम। सम्यक्। ततः तत्र ग्लुच् इति ग्लुचु इति अग्रे धातुः वर्तते खलु, तस्यापि रूपाणि वदामः। आम्, तस्यापि मूले लुङः एव विशेषः प्रदत्तः वर्तते, स च अस्माभिः पूर्वमुक्तः एव। रूपाणि वदामः। लिटि लटि ग्लोचति ग्लोचतः ग्लोचन्ति ग्लोचसि ग्लोचतः ग्लोचतः ग्लोचामि ग्लोचावः ग्लोचामः। तदनन्तरं जुग्लोच जुग्लोच जुग्लो जुग्लोच जुग्लुचु जुग्लुचतुः जुग्लोच जुग्लुचतुः जुग्लुचुः जुग्लोचितः जुग्लुचथुः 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 यतोहि गुणः न भवति। जुग्लुच जुग्लो जुग्लोच जुग्लुचिव जुग्लुचिम एवं रूपाणि भवन्ति। जुग्ल जुग् धातुः कथमस्ति? धातुः अस्ति ग्लुच् ग्लुच्। तर्हि पुनः वदामि। जुग्लोच जुग्लुच ग्लु लु लु इति अस्ति खलु, उकारः अस्ति। आमां। जुग्लोच जुग्लुचतुः जुग्लुचुः जुग्लोचिथ जुग्लुचथुः जुग्लुच जुग्लोच जुग्लुचिव जुग्लुचिम। सम्यक्। लुट् ग्लोचिता ग्लोचितारो ग्लोचितारः ग्लोचितासि ग्लोचितास्तः ग्लोचितास्तः ग्लोचितास्मि ग्लोचितास्वः ग्लोचितास्मः। लृट् ग्लोचिष्यति ग्लोचिष्यतः ग्लोचिष्यन्ति ग्लोचिष्यसि ग्लोचिष्यथः ग्लोचिष्यथः ग्लोचिष्यामि ग्लोचिष्यावः ग्लोचिष्यामः। तदनन्तरं लोट् ग्लोचतु ग्लोचतां ग्लोचन्तु ग्लोचतु ग्लोचतात् ग्लोचतां ग्लोचन्तु ग्लोच ग्लोचतात् ग्लोचतं ग्लोचत ग्लोचानि ग्लोचाव ग्लोचाम। लङ् अग्लोचत् अग्लोचताम् अग्लोचन् अग्लोचः अग्लोचतम् अग्लोचत अग्लोचम् अग्लोचाव अग्लोचाम। लिङ् ग्लोचेत् ग्लोचेतां ग्लोचेयुः ग्लोचेः ग्लोचेतं ग्लोचेत ग्लोचेयं ग्लोचेव ग्लोचेम ग्लोचेयं ग्लोचेव ग्लोचेम। तदनन्तरम् अग्रे तत्र भवति आशीर्लिङ् एवं खलु। आम्। ग्लुचात् ग्लुचास्तां ग्लुचासो ग्लुचाः ग्लुचास्तं ग्लुचास ग्लुचासं ग्लुचास्व ग्लुचास्म। सम्यक्। ग्लुञ्च्। आम्। तदनन्तरम् इदानीं अग्रे वर्तते ग्लुचु धातोः लुङ् लकारः खलु वक्तव्यः अस्माभिः। आम्। तर्हि तत्र अङः पक्षे अग्लुचत् वदामि। अग्लुचत् अग्लुचताम् अग्लुचन् अग्लुचः अग्लुचतम् अग्लुचत अग्लुचम् अग्लुचाव अग्लुचाम। अङभावपक्षे अग्लोचित् अग्लोचिष्टा अग्लोचित् अग्लोचिष्टाम् अग्लोचिषुः अग्लोचीः अग्लोचिष्टम् अग्लोचिष्ट अग्लोचिषम् अग्लोचिष्व अग्लोचिष्म। सम्यक्। लृङ् लकारे अग्लोचिष्यत् अग्लोचिष्यत् अग्लोचिष्यताम् अग्लोचिष्यन् अग्लोचिष्यः अग्लोचिष्यतम् अग्लोचिष्यत अग्लोचिष्यम् अग्लोचिष्याव अग्लोचिष्याम। एवम् अस्य रूपाणि अत्र ज्ञेयानि। सम्यक्। आम्। अग्रे व्याख्यातः किं कथयति? ग्लुञ्चु शसजेति। मूले पश्यन्तु। ग्लुञ्चु नाम तत्र अस्माभिः नैव, ततः पूर्वं तु अन्येपि धातवः सन्ति खलु। कुज धातुः अस्ति। नवनवत्युत्तरशततमः धातुः कुजु कुजु इति अस्ति एवं खलु। अतः तत्सम्बन्धीनि रूपाणि अपि वक्तव्यानि।
कुजु खुजु इति धातुद्वयं वर्तते खलु। अतः एतेषां सर्वेषामपि धातूनां रूपाणि चोरान् बुद्धौ संस्थाप्य वदामः, तदा अग्रे स्मरणे अपि स्थास्यन्ति। एवं खलु, यस्मिन् यस्मिन् अर्थे यः यः धातुः वर्तते तत्तद् अर्थसम्बद्धं प्रकरणं वा वाक्यानि वा बुद्धौ प्रचलन्ति भवेयुः, तदा व्यवहारकाले ते धातवः स्मर्यन्ते। अस्तु, आन्तरे कुज लघुपदगुणः। कोजति कोजतः कोजन्ति कोजसि कोजथः कोजथः कोजामि कोजावः कोजामः। लिटि चुकोज चुकुजतुः चुकुजुः चुकोजितः चुकुजथुः चुकुज चुकोज चुकुजिव चुकुजिम। सम्यक्। लुट् कोजिता कोजितारो कोजितारः कोजितासि कोजितास्थः कोजितास्थ कोजितास्मि कोजितास्वः कोजितास्मः। लृट् कोजिष्यति कोजिष्यतः कोजिष्यन्ति कोजिष्यसि कोजिष्यथः कोजिष्यथः कोजिष्यामि कोजिष्यावः कोजिष्यामः। लोट् कोजतु कोजतात् कोजतां कोजन्तु कोज कोजतात् कोजतं कोजत कोजामि कोजाव कोजामः। ततः लङ् अकोजत् अकोजताम् अकोजन् अकोजः अकोजतम् अकोजत अकोजम् अकोजाव अकोजामः। ततः अग्रे कोजेत् कोजेतां कोजेयुः कोजेः कोजेतं कोजेत कोजेयं कोजेव कोजेमः। तदनन्तरं लिङ् कुज्यात् कुज्यास्तां कुज्यासुः कुज्याः कुज्यास्तं कुज्यास्त कुज्यासं कुज्यास्व कुज्यासं कुज्यास्व कुज्यास्म। नाम आशीर्लिङ् आसीत् एतत्। अग्रे लुङ्, अत्र अङः प्रसङ्गः नास्ति, अतः एकविधमेव रूपं भविष्यति सर्वत्र। अकोजीत् अकोजिष्टाम् अकोजिषुः अकोजीः अकोजिष्टम् अकोजिष्ट अकोजिषम् अकोजिष्व अकोजिष्म। तदनन्तरं लृङ् अकोजिष्यत् अकोजिष्यताम् अकोजिष्यन् अकोजिष्यः अकोजिष्यतम् अकोजिष्यत नैव मध्यमपुरुषे अकोजिष्यः अकोजिष्यतम् अकोजिष्यत, उत्तमपुरुषे अकोजिष्यम् अकोजिष्याव अकोजिष्याम। सम्यक्। तदनन्तरं खुजु इति अस्ति खलु अग्रे। खुजु खोजति उर्दू मध्ये अयं धातुः उपयुज्यते खलु, खोजता है परन्तु तत्र तु अन्वेषणार्थः भवति, अत्र तु चौर्यार्थः अस्ति। अनेकार्थत्वात् अन्वेषणार्थः तत्र संस्कृते स्यात् वा इति द्रष्टव्यम्। अस्तु, खोजति खोजतः खोजन्ति खोजसि खोजथः खोजतः खोजामि खोजावः खोजामः। चुखोज चुखुजतुः चुखुजुः चुखोजितः चुखुजथुः चुखुज चुखोज चुखुजिव चुखुजिम। सम्यक्। लटि क्षन्तव्यः लुटि खोजिता खोजितारो खोजितारः खोजितासि खोजितास्थः खोजितास्थ खोजितास्मि खोजितास्वः खोजितास्मः। लृटि खोजिष्यति खोजिष्यतः खोजिष्यन्ति खोजिष्यसि खोजिष्यथः खोजिष्यथः खोजिष्यामि खोजिष्यावः खोजिष्यामः। तदनन्तरं लोटि, तत्र खोजतु खोजतात् खोजतां खोजन्तु खोज खोजतात् खोजतं खोजत खोजानि खोजाव खोजाम। अनन्तरं लङि अखोजत् अखोजताम् अखोजन् अखोजः अखोजतम् अखोजत अखोजम् अखोजाव अखोजाम। विधिलिङि खलु खोजेत खोजेतां खोजेयुः खोजेः खोजेतं खोजेत खोजेयं खोजेव खोजेम। आशीर्लिङि खुज्यात् खुज्यास्तां खुज्यासुः खुज्याः खुज्यास्तं खुज्यास्त खुज्यासं खुज्यास्व खुज्यास्म। तदनन्तरं अग्रे लुङ् अखोजीत अखोजिष्टाम् अखोजिषुः अखोजीः अखोजिष्टम् अखोजिष्ट अखोजिषम् अखोजिष्व अखोजिष्म। आशीर्लिङ् अखोजिष्यत् अखोजिष्यताम् अखोजिष्यन् अखोजिष्यः अखोजिष्यतम् अखोजिष्यत नैव मध्यमपुरुषे अखोजिष्यः अखोजिष्यतम् अखोजिष्यत अखोजिष्यम् अखोजिष्याव अखोजिष्याम। सम्यक्। खुजु धातुः अपि तत्र कुजु खुजु इत्यनयोः एकमेकं रूपं मूले प्रदत्तम् इति उक्तमेव खलु। अकोजीत् अखोजीत् यत्र विशेषः वर्तते लुङः एव रूपं प्रदत्तं। नाम अत्र द्विविधं रूपं न भवति, यतोहि जुरुस्तम्भ इत्यादिसूत्रे अस्य परिगणनं नास्ति, विकल्पेन च्लेः अङ्कार्याय। सम्यक्।
इति 200 धातून् वयं पठितवन्तः। सम्यक्। तत्र ग्रन्थस्य आरम्भे अपि किञ्चित् अस्माभिः समासेन दृष्टमासीत्। तत्र वयं भ्वादिप्रकरणे कति धातवः सन्ति इति चेत् तत्र टु ओष्वी गतिवृद्ध्योः इत्यस्ति। सम्यक्। तत् सोऽयं धातुः 10,10,सहस्रतमः धातुः वर्तते। तर्हि 10,000,000 धातवः अस्मिन् भ्वादिगणे वर्तन्ते। तत्र अस्माभिः 200 धातवः एतावता पठिताः वर्तन्ते। 10,800 धातवः अत्र अस्माभिः इतोपि पठनीयाः वर्तन्ते। सम्यक्। अस्तु। नाम यद्यपि गणनया किमपि न, परन्तु एकः वयं को स्मः, कियान् भागः पठितः, कियान् पठनीयः वर्तते इति बुद्धौ किञ्चित् स्मरणमपि भवति, उत्साहः अपि भवति। ओह्, मया एतावत् साधितम् इति। अस्तु। तदनन्तरं अग्रे 1,200तमः धातुः वर्तते ग्लुचु। अग्रे शस्ज इति धातुद्वयं गत्यर्थकं वर्तते। सम्यक्। नैव ग्लुञ्चु ग्लुञ्चु ग्लुचु इति न, ग्लुञ्चु शश्च। ग्लुञ्चु इति धातुः जिरुस्तम्भु इत्यादि सूत्रे पठितः वर्तते। अतः अत्र लुङि किञ्चित् अस्माभिः जागरूकैः भाव्यं। तत्र द्विविधं रूपम् अत्र वक्तव्यं। सम्यक्। व्याख्याता कथयति आद्यो नोपधः नाम ग्लुञ्च इति धातुः नोपधः, तत्र अनुस्वारपरसवर्णत्वात् ञकारः दृश्यते। सम्यक्। द्वितीयस्तु शोपदेशः, द्वितीयः शोपदेशः वर्तते। कुतः? अचपरकसादित्वात्, नाम पूर्वं कारिकाया पठिता तदनुसारं। तत्र आद्यस्य लुङि विशेषमाः अङ्वेति। अस्तु, तद् लुङि एव पश्यामः। लुङि विशेषः अस्ति, तर्हि लुङं यावत् आदौ प्राप्नुमः। लुङं यावत् प्राप्तुं किं कर्तव्यम्? अस्य धातोः अन्यानि अपि रूपाणि अस्माभिः वक्तव्यानि। अस्तु। तर्हि ग्लुञ्च एषः धातुः, तस्य लटि तत्र ग्लुञ्चति। अत्र उकारस्य गुणः न भवति, यतोहि सः उपधाभूतः नास्ति। अतः तर्हि ग्लुञ्चति ग्लुञ्चतः ग्लुञ्चन्ति ग्लुञ्चसि ग्लुञ्चथः ग्लुञ्चतः ग्लुञ्चामि ग्लुञ्चावः ग्लुञ्चामः। सम्यक्। तदनन्तरं जुग्लुञ्च इत्यस्ति खलु। नाम इत्यादीनि रूपाणि तत्र लिटि वक्तव्यानि। जुग्लुञ्च जुग्लुञ्चतुः जुग्लुञ्च जुग्लुञ्चतुः जुग्लुञ्चुः जुग्लुञ्चिथ जुग्लुञ्चथुः जुग्लुञ्च जुग्लुञ्च जुग्लुञ्चिव जुग्लुञ्चिव। सम्यक्। लोट् ग्लुञ्चिता ग्लुञ्चितारो ग्लुञ्चितारः ग्लुञ्चितासि ग्लुञ्चितास्थः ग्लुञ्चितास्थः ग्लुञ्चितास्मि ग्लुञ्चितास्वः ग्लुञ्चितास्मः। लृट् ग्लुञ्चिष्यति ग्लुञ्चिष्यतः ग्लुञ्चिष्यन्ति ग्लुञ्चिष्यसि ग्लुञ्चिष्यतः ग्लुञ्चिष्यतः ग्लुञ्चिष्यामि ग्लुञ्चिष्यावः ग्लुञ्चिष्यामः। लोट् ग्लुञ्चतु ग्लुञ्चतात् ग्लुञ्चतां ग्लुञ्चन्तु ग्लुञ्च ग्लुञ्च ग्लुञ्चतात् ग्लुञ्चतं ग्लुञ्चत ग्लुञ्चानि ग्लुञ्चाव ग्लुञ्चामः। तदनन्तरं लङ् अग्लुञ्चत् अग्लुञ्चताम् अग्लुञ्चन् अग्लुञ्चः अग्लुञ्चतम् अग्लुञ्चत अग्लुञ्चम् अग्लुञ्चाव अग्लुञ्चाम। ततः लिङ् ग्लुञ्चेत् ग्लुञ्चेतां ग्लुञ्चेयुः ग्लुञ्चेः ग्लुञ्चेतं ग्लुञ्चेत ग्लुञ्चेयं ग्लुञ्चेव ग्लुञ्चेम। आशीर्लिङ् ग्लुच्यात् ग्लुच्यास्तां ग्लुच्यासो ग्लुच्याः ग्लुच्यास्तं ग्लुच्यास्त ग्लुच्यासं ग्लुच्यास्व ग्लुच्यास्म। तदनन्तरं लुङ् अग्लुचत्, नाम तदेव अत्र अङ् भविष्यति। दृस्तम्भु मृचु म्लुचु गुरुचु ग्लुचु ग्लुञ्चु ग्लुञ्च धातुः अपि अस्ति इति कृत्वा अतः अङः पक्षे अग्लुचत् अग्लुचताम् अग्लुचन् अग्लुचः अग्लुचतम् अग्लुचत। आम्। अत्र अग्लुचत् किं मूले किं रूपं दत्तम्? अग्लुचत् एवं खलु। आं, तत्रैव कथयन्नस्ति व्याख्याता अङ्वेति इति। लुङि अङ्वा कथयति चिरुस्तम्भु इत्यनेन इति शेषः। कथयति ग्लुचु ग्लुञ्च्वोः पृथग्ग्रहणसामर्थ्यात्
न लोपो नेति वृत्तिकृत् नाम न लोपः अत्र न भवति इति वृत्तिकारः कथयति। सम्यक् नाम ग्लुचु ग्लुञ्चोः पृथग्ग्रहणसामर्थ्यात् पृथग्ग्रहणं कृतम् अतः, अन्यथा वैशिष्ट्यमेव न स्यात् खलु, एवं किल। तर्हि नलोपयुक्तमेव रूपं यदि स्यात् तर्हि तत्तु ग्लुचु इत्यनेनापि सिद्ध्यति स्म खलु। तर्हि ग्लुञ्चु इत्यस्य धातोः पठनस्य प्रयोजनं किम्? प्रयोजनमिति चेत् अन्येषु लकारेषु वर्तते एव खलु। तत्र ग्लोचति इति अपेक्षितम्, अत्र ग्लुञ्चति इति अपेक्षितम् इति वृत्तिकृत् कथयति। परन्तु सः पक्षः तथा न युज्यते इति भाति। यतोहि अन्यत्र प्रयोजनमस्ति खलु। अन्यत्र क्वापि प्रयोजनं यदि न स्यात् ग्लुञ्चु इति धातोः आरम्भस्य, यतोहि तत्र तु ग्लोचति इति भवति ग्लुचु इत्यस्य, ग्लुञ्चु इत्यस्य ग्लुञ्चति इति भवति। एवमेव अन्येषु लकारेषु अपि व्यत्यासः अस्ति एव किल। अतः वृत्तिकृतः मते अथवा प्रतिपादने तत्र तथा बलं न दृश्यते। अत एव मूले तत्र नलोपपुरस्सरं तत्र अङः पक्षे रूपम् उक्तं वर्तते। सम्यक् अङः पक्षे अपि नैव अङभावपक्षे तु न लोपः तत्र न दृश्यते, एवं खलु। अतः प्रकृते नाम तत्र अत्र तु नकारस्य लोपः भविष्यत्येव क्व आशीर्लिङ्गे। तत्र तु ग्लुचात् ग्लुचास्तां ग्लुचासो ग्लुचाः ग्लुचास्तं ग्लुचास्तो ग्लुचासं ग्लुचास्व ग्लुचासं ग्लुचास्व ग्लुचास्म एवं रूपाणि दृष्टानि खलु। परन्तु प्रकृते अङ् आगच्छति खलु, स च ङित्वं भजते। अतः अनिदितां हरोधायाः ङितित्यस्य निमित्तानि लभ्यन्ते इति कृत्वा अङः पक्षे तत्र नकारस्य श्रवणं न स्यात्। यतोहि नोपधः अयं धातुः इति कृत्वा मूले अग्लुचत् इति रूपं प्रदत्तं। सम्यक्। तर्हि कथं रूपाणि? अग्लुचत् अग्लुचताम् अग्लुचन् अग्लुचः अग्लुचतम् अग्लुचत अग्लुचम् अग्लुचाव अग्लुचाम। सम्यक्। ततश्च तदभावपक्षे अग्लुञ्चीत्, यतोहि अत्र नलोपाय निमित्तं किमपि नास्ति। अतः नकारः तथैव अत्र श्रुतः भविष्यति। सम्यक्। नकारः तथैव अत्र श्रोष्यते। अतः अग्लुञ्चीत् अग्लुञ्चिष्टाम् अग्लुञ्चिषुः अग्लुञ्चीः अग्लुञ्चिष्टम् अग्लुञ्चिष्ट अग्लुञ्चिषम् अग्लुञ्चिष्व अग्लुञ्चिष्म एवं रीत्या अत्र रूपाणि भवन्ति। लृङि अग्लुञ्चिष्यत् अग्लुञ्चिषताम् अग्लुञ्चिष्यन् अग्लुञ्चिष्यः अग्लुञ्चिष्यतम् अग्लुञ्चिष्यता अग्लुञ्चिष्यम् अग्लुञ्चिष्याव अग्लुञ्चिष्याम। सम्यक्। एवं रीत्या रूपाणि अत्र भवन्ति इति ग्लुञ्चु इति धातोः विशेषः दृष्टः। इदानीं षस्ज इति अस्ति अग्रे। तत्र कथयति सस्येति। मूले पश्यन्तु, सस्यश्चुत्वेन शः नाम आदौ धात्वादेः शस्सः इत्यनेन षकारस्य स्थाने सकारः भवति। सस् स इति आयाति, एवं खलु। तदेव कथयति सत्वे व्याख्यातारं पश्यन्तु। धात्वादेः सत्वे सस्ज इति स्थिते सस्ज इति लभ्यते। द्वितीयस्य सकारस्य श्चुत्वेन षकारः इत्यर्थः। पश्यन्तु मूलावस्थायां धातुः कथमस्ति? षस्ज इति, एवं खलु। धात्वादेशः षस्सः इत्यनेन कथं जातः? सस्ज इति। सस्ज इत्यवस्थायां द्वितीयस्य सकारस्य नाम द्वितीयः यः सकारः वर्तते तस्य स्तोश्चुनाश्चु इत्यनेन श्चुत्वेन षकारः भवति। सस्ज इति धातुः सिद्धः भवति। सम्यक्। मानवः तस्य तत्र कथयति अग्रे सस्य श्चुत्वेन शः तस्य जष्ट्वेन जः। तस्य अर्थात् षकारस्य झलां झषि इति जकारः इति इत्यर्थः। नाम जष्ट्वेन जकारः आयाति। झलां झषि सुध्युपास्य इत्यादिषु पठितं खलु सूत्रं, तेन जष्ट्वं भवति। अतः तत्र सज्ज इति धातोः रूपं लब्धं भवति। सम्यक्। सज्ज इति। तस्य लटि कथं रूपाणि इति चेत् तत्र
अन्यदपि किमपि उच्यमानं वर्तते खलु अयम् आत्मनेपद्यपि नाम आत्मनेपदी अपि अयं धातुः वर्तते तत्र विनिगमकं किम् इति तु व्याख्यात्रा चर्चा न क्रियते तत्त्वबोधिन्यामपि नास्ति प्रायः धातुपाठे एव तथा उक्तं स्यात् अतः स्यात् भवतु परस्मैपदे आदौ रूपाणि वदामः आत्मनेपदी अपि वदिष्यामः अस्तु सज्जति सज्जतः सज्जन्ति कस्मिन् अर्थे च धातुद्वयमिदं तदपि बुद्धौ स्थापनीयं गत्यर्थके सम्यक् सज्जति सज्जीकरोमि सज्जीकरोतु एवं रीत्या अस्माभिः असकृतप्रयोगाः क्रियन्ते सम्यक् अतः अवधानं कुर्वन्तु अत्र धातौ कथम् अत्र मूलतः धातुः भवति इति अस्तु तर्हि सज्जति सज्जतः सज्जन्ति सज्जसि सज्जतः सज्जतः सज्जामि सज्जावः सज्जामः लिटि ससज्ज ससज्जतुः ससज्जुः ससज्जितः ससज्जतुः ससज्ज ससज्ज ससज्जिव ससज्जिम लुटि सज्जिता सज्जितारौ सज्जितारः सज्जितासि सज्जितास्थः सज्जितास्थः सज्जितास्मि सज्जितास्वः सज्जितास्मः लृटि सज्जिष्यति सज्जिष्यतः सज्जिष्यन्ति सज्जिष्यसि सज्जिष्यतः सज्जिष्यतः सज्जिष्यामि सज्जिष्यावः सज्जिष्यामः लोटि सज्जतु सज्जतात् सज्जतां सज्जन्तु सज्जतात् सज्जतं सज्जता सज्जानि सज्जाव सज्जाम असज्जत् असज्जताम् असज्जन् लङि लङि असज्जः असज्जतम् असज्जत असज्जम् असज्जाव असज्जाम लिङि सज्जेत सज्जेतां सज्जेयुः सज्जेः सज्जेतं सज्जेत सज्जेयं सज्जेव सज्जेम आशिलिङि सज्जात् सज्जास्तां सज्जासु सज्जाः सज्जास्तं सज्जास्त सज्जाः नैव सज्जासं सज्जास्व सज्जास्म लुङि असज्जीत् असज्जिष्टाम् असज्जिषुः असज्जीः असज्जिष्टम् असज्जिष्टा असज्जिषम् असज्जिष्व असज्जिष्म लृङि असज्जिष्यत् असज्जिष्यताम् असज्जिष्यन् असज्जिष्यतं नैव असज्जिष्यः असज्जिष्यतम् असज्जिष्यतम् असज्जिष्यत असज्जिष्यम् असज्जिष्याव असज्जिष्याम सम्यक् अग्रे उक्तम् अयम् आत्मनेपदी पद्यपि नाम आत्मनेपदी अपि अयं धातुः भवति इति भावः अतः आत्मनेपदी अपि रूपाणि वदामः सज्जते सज्जेते सज्जन्ते सज्जसे सज्जेते सज्जध्वे सज्जे सज्जावहे सज्जामहे लिटि ससज्जे ससज्जाते ससज्जिरे ससज्जिषे ससज्जाते ससज्जिध्वे ससज्जे ससज्जिवहे ससज्जिमहे एवं खलु ततः लुटि सज्जिता सज्जितारौ सज्जितारः सज्जितासे सज्जितासाथे सज्जिताध्वे सज्जिताहे सज्जितास्वहे सज्जितास्महे लृटि सज्जिष्यते सज्जिष्येते सज्जिष्यन्ते सज्जिष्यसे सज्जिष्येते सज्जिष्यद्वे सज्जिष्ये सज्जिष्यावहे सज्जिष्यामहे लिटि सज्जतां सज्जेतां सज्जन्तां सज्जस्व सज्जेथां सज्जध्वं सज्जै सज्जावहै सज्जामहै लोटि नैव लङि असज्जत असज्जेताम् असज्जन्त असज्जथाः असज्जेथाम् असज्जध्वम् असज्जे असज्जावहि असज्जामहि लिङि सज्जेत सज्जेयातां सज्जेयुः नैव सज्जेत सज्जेयातां सज्जेरन् सज्जेथाः सज्जेयाथां सज्जेवहि सज्जेध्वं सज्जेय सज्जेवहि सज्जेमहि आशिलिङि सज्जीशीष्ट सज्जीशीयास्तां सज्जीशीरन् सज्जीशीष्ठाः सज्जीशीयास्तां सज्जीशीध्वं सज्जीशीय सज्जीशीवहि सज्जीशीमहि ततः लुङि असज्जिष्ट असज्जिषाताम् असज्जिषत असज्जिष्ठाः असज्जिषाथाम् असज्जिष्ठम् असज्जिषि असज्जिष्वहि असज्जिष्महि आशिलिङि असज्जिष्यत असज्जिषेताम् असज्जिष्यन्त नैव लृङि लृङि असज्जिष्यत असज्जिषेताम् असज्जिष्यन्त असज्जिषथाः असज्जिषेथाम् असज्जिषध्वम् असज्जिष्ये असज्जिष्यावहि असज्जिष्यामहि एवम् आत्मनेपदी अपि अस्य रूपाणि अस्माभिः अवगन्तव्यानि सम्यक् किमग्रे कथयति पश्यामः 3अधिकद्विशततमः धातुः गुजि अव्यक्ते शब्दे प्रसिद्धः धातुः रूपाणि अस्माभिः आधिक्येन अस्य प्रयुज्यन्ते श्रूयन्ते च व्याख्याता कथयति इदित्वात् आशीर्लिङि न लोपो न इत्यतः आह गुञ्ज्यात् इति सम्यक् तर्हि रूपाणि वदामः
आं गुञ्जति गुञ्जतः गुञ्जन्ति गुञ्जसि गुञ्जथः गुञ्जथः गुञ्जामि गुञ्जावः गुञ्जामः लिटि जुगुञ्ज जुगुञ्जतुः जुगुञ्जुः जुगुञ्जिथः जुगुञ्जथुः जुगुञ्ज जुगुञ्ज जुगुञ्जिव जुगुञ्जिम ततः लुट् गुञ्जिता गुञ्जितारो गुञ्जितारः गुञ्जितासि गुञ्जितास्थः गुञ्जितास्थः गुञ्जितास्मि गुञ्जितास्वः गुञ्जितास्मः लृट् गुञ्जिष्यति गुञ्जिष्यतः गुञ्जिष्यन्ति गुञ्जिष्यसि गुञ्जिष्यथः गुञ्जिष्यथः गुञ्जिष्यामि गुञ्जिष्यावः गुञ्जिष्यामः लोट् गुञ्जतु गुञ्जतात् गुञ्जतां गुञ्जन्तु गुञ्ज गुञ्जतात् गुञ्जतं गुञ्जत गुञ्जानि गुञ्जाव गुञ्जामा लङ् अगुञ्जत् अगुञ्जताम् अगुञ्जन् अगुञ्जः अगुञ्जतम् अगुञ्जत अगुञ्जम् अगुञ्जाव अगुञ्जाम ततः विधिलिङ् गुञ्जेत गुञ्जेतां गुञ्जेयुः गुञ्जेः गुञ्जेतं गुञ्जेत गुञ्जेयं गुञ्जेव गुञ्जेम आशीलिङ् अनिदितां हलोदायाग्निति न प्रवर्तते यतोहि इदित् अस्ति तेन तु अनिदितामेव क्रियते अतः गुञ्जात् गुञ्जास्तां गुञ्जासुः गुञ्जाः गुञ्जास्तं गुञ्जास्त गुञ्जासं गुञ्जास्व गुञ्जास्म ततः लुङ् अगुञ्जीत् अगुञ्जिष्टाम् अगुञ्जिषुः अगुञ्जीः अगुञ्जिष्टम् अगुञ्जिष्ट अगुञ्जिषि अगुञ्जिष्वहि अगुञ्जिष्महि तदनन्तरम् अगुञ्जिष्यत् अगुञ्जिष्यताम् अगुञ्जिष्यन् अगुञ्जिष्यः अगुञ्जिष्यतम् अगुञ्जिष्यत अगुञ्जिष्यम् अगुञ्जिष्याव अगुञ्जिष्याम सम्यक् तदनन्तरम् एवम् अग्रे इदानीं कः धातुः अस्ति इति पश्यामः गुञ्जति गुञ्जात् इति मूले उक्तम् अग्रे अर्चपूजायाम् इत्यस्ति तत्र मूले अपि कथितम् अर्चपूजायाम् एकमेव क्रियापदं मूले प्रदत्तम् आनर्च अस्तु आम् तर्हि अधुना वयम् अग्रे पश्यामः मूले नाम व्याख्यात्र उच्यते लिटि तस्मान् नुडुद्विहल इति नुडं मत्वाः आनर्चेति म्लेच्छ इत्यादि अस्तु तद् अग्रिमधातुविषये उच्यते भवतु नाम इदानीम् अर्च इत्यस्य धातोः रूपाणि वदामः अर्चति अर्चतः अर्चन्ति अर्चसि अर्चथः अर्चथः अर्चामि अर्चावः अर्चामः तस्मान् नुडुद्विहलः इति भविष्यति खलु अर्च अर्च आ अर्च अत आदेः आ अर्च तस्मान् नुडुद्विहलः आ न अर्च आनर्च आनर्च आनर्चतुः आनर्चुः आनर्चितः आनर्चतुः आनर्च आनर्च आनर्चिव आनर्चिम लुटि अर्चिता अर्चितारो अर्चितारः अर्चितासि अर्चितास्थः अर्चितास्थः अर्चितास्मि अर्चितास्वः अर्चितास्मः लृटि अर्चिष्यति अर्चिष्यतः अर्चिष्यन्ति अर्चिष्यसि अर्चिष्यथः अर्चिष्यथः अर्चिष्यामि अर्चिष्यावः अर्चिष्यामः ततः लोटि अर्चतु अर्चतात् अर्चताम् अर्चन्तु अर्च अर्चतात् अर्चतम् अर्चत अर्चानि अर्चाव अर्चाम तदनन्तरं लङि आर्चत् इति कुतः यतोहि आडागमः भविष्यति आर्चत आर्चताम् आर्चन् आर्चः आर्चतम् आर्चत आर्चम् आर्चाव आर्चाम तदनन्तरं लिङ् अर्चेत् अर्चेताम् अर्चेयुः अर्चेः अर्चेतम् अर्चेत अर्चेयम् अर्चेव अर्चेम विधिलिङ् अर्चात् अर्चास्ताम् अर्चासुः अर्चाः अर्चास्तम् अर्चास्त अर्चासम् अर्चास्व अर्चास्म लुङि अपि आडागमः आर्चीत् आर्चिष्टाम् आर्चिषुः आर्चीः आर्चिष्टम् आर्चिष्ट आर्चिषम् आर्चिष्व आर्चिष्म लृङि आर्चिष्यत् अत्रापि आडागमः आर्चिष्यत् आर्चिष्यताम् आर्चिष्यन् आर्चिष्यः आर्चिष्यतम् आर्चिष्यत आर्चिष्यम् आर्चिष्याव आर्चिष्याम सम्यक् इति इमानि रूपाणि अत्र अवगन्तव्यानि सम्यक् अग्रे व्याख्याता कथयति म्लेच्छेत्यादि स्पष्टं तत्र तत्र रूपाणि वदामः मूले उक्तं खलु म्लेच्छ अव्यक्ते शब्दे अव्यक्तशब्दार्थे अयं धातुः भवति अग्रे कथयति मूले एव अस्फुटे पशब्दे च इत्यर्थः नाम अस्फुटः अपशब्दः यः भवति तस्मिन् अर्थे अपि अयं धातुः प्रयुज्यते
मूले रूपद्वयं प्रदत्तं वर्तते। म्लेच्छति इत्येकं, मिम्लेच्छ इति च अपरं। सम्यक्। अतः रूपाणि वदामः। आदौ लटि। म्लेच्छति म्लेच्छतः म्लेच्छन्ति म्लेच्छसि म्लेच्छथः म्लेच्छतः म्लेच्छामि म्लेच्छावः म्लेच्छामः। सम्यक्। तदनन्तरं मिम्लेच्छ इति रूपम् एकं प्रदत्तं वर्तते। तदेव म्लेच्छ म्लेच्छ अ अभ्यासस्य मे अवशिष्यते। मे म्लेच्छ अ ह्रस्वः एचिक् ह्रस्वादेश इत्यनेन इकारः ह्रस्वत्वेन आयाति। मिम्लेच्छ अ मिम्लेच्छ मिम्लेच्छ मिम्लिच्छतुः एवं खलु। तत्र मिम्लेच्छ इति वर्तते खलु। द्विवचने कथम्? आम्, म्लेच्छ अतुस्, म्लेच्छ म्लेच्छ अतुस्, म्ले म्लेच्छ अतुस्, मे म्लेच्छ अतुस्, मी म्लेच्छ अतुस्। अतः मिम्लेच्छतुः इति रूपं द्विवचने अत्र अवगन्तव्यं। बहुवचने च मिम्लेच्छुः। सम्यक्। अतः तत्र मध्यमपुरुषे मिम्लेच्छिथ, मिम्लेच्छथुः, मिम्लेच्छ। उत्तमपुरुषे मिम्लेच्छ, मिम्लेच्छिव, मिम्लेच्छिम। एवं रीत्या रूपाणि भवन्ति। सम्यक्। अस्तु, अग्रे लोटि। म्लेच्छिता म्लेच्छितारो म्लेच्छितारः म्लेच्छितासि म्लेच्छितास्तः म्लेच्छितास्थः म्लेच्छितास्मि म्लेच्छितास्वः म्लेच्छितास्मः। लृट्। म्लेच्छिष्यति म्लेच्छिष्यतः म्लेच्छिष्यन्ति म्लेच्छिष्यसि म्लेच्छिष्यथः म्लेच्छिष्यथः म्लेच्छिष्यामि म्लेच्छिष्यावः म्लेच्छिष्यामः। अग्रे म्लेच्छतु म्लेच्छतात् म्लेच्छतां म्लेच्छन्तु म्लेच्छ म्लेच्छतात् म्लेच्छतं म्लेच्छत म्लेच्छानि म्लेच्छाव म्लेच्छामः। लङ्। अम्लेच्छत् अम्लेच्छताम् अम्लेच्छन् अम्लेच्छः अम्लेच्छतम् अम्लेच्छत अम्लेच्छम् अम्लेच्छाव अम्लेच्छामः। लिङ्। म्लेच्छेत् म्लेच्छेतां म्लेच्छेयुः म्लेच्छेः म्लेच्छेतं म्लेच्छेत म्लेच्छेयं म्लेच्छेव म्लेच्छेम। आशीर्लिङ् लकारे तत्र म्लेच्छात् एवं खलु। म्लेच्छ तत्र यासुड् इति भवति खलु। तर्हि तत्र म्लेच्छात् इत्येव किल रूपम्। आम्, म्लेच्छात् म्लेच्छास्तां म्लेच्छासुः म्लेच्छाः म्लेच्छास्तं म्लेच्छास्तं म्लेच्छासं म्लेच्छास्व म्लेच्छास्म। लुङि। अम्लेच्छीत् अम्लेच्छिष्टाम् अम्लेच्छिषुः अम्लेच्छीः अम्लेच्छिष्टम् अम्लेच्छिष्ट अम्लेच्छिषम् अम्लेच्छिष्व अम्लेच्छिष्म। तदनन्तरं लृङ्। अम्लेच्छिष्यत् अम्लेच्छिष्यताम् अम्लेच्छिष्यन् अम्लेच्छिष्यः अम्लेच्छिष्यतम् अम्लेच्छिष्यत अम्लेच्छिष्यम् अम्लेच्छिष्याव अम्लेच्छिष्याम। सम्यक्। अग्रे कथयति तुकि लच्छतीति रूपं ललच्छ ललच्छतुः। अग्रे उक्तं खलु लच्छ लाछि लक्षणे एतद् रूपद्वयं भवति। लक्षण नाम रूपद्वयं मूले प्रदत्तं वर्तते। वस्तुतः धातुद्वयं लछ लछ लाछि इति वर्तते। लक्षणे लक्षणार्थे वर्तते। एवं खलु ललच्छ ललाञ्छ आम् लाच् इति इति वर्तते खलु। अतः ललाञ्छ एवं रीत्या रूपं प्रदत्तं वर्तते। सम्यक्। व्याख्याता कथयति तुकि लच्छति इति रूपं नाम छे च इत्यनेन तुगागमः भविष्यति खलु। ह्रस्वात् छकारे परतः तुक् इति आगमः भवति इति खलु उच्यते। अतः तत्र यद्यपि मूले लछ इति वर्तते परन्तु तुकि सति लच्छ इति अत्र रूपम् आगमिष्यति इति अस्ति। सम्यक्। अग्रे व्याख्यातरा उक्तं ललच्छ ललच्छतुः इति। अस्तु, इतः अग्रे नाम लच्छधातोः यानि रूपाणि सन्ति तेषां रूपाणां वाचनम् अपि च लाछि इत्यादीनामपि अग्रे विद्यमानानां धातूनां रूपाणां वाचनं वयम् अग्रिमे पाठे करिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः।
श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुज्यमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च भ्वादिप्रकरणस्यास्य अस्माकं क्रमे पञ्चसप्ततितमः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।